श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जालवातानयैर्युक्तं जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि काञ्चनैः स्फाटिकैरपि जालवातायनैर्युक्तं जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानील इन्द्रनीलमहानील मणिप्रवरवेदिकं मणिप्रवरवेदिकम् इन्द्रनीलमहानील इन्द्रनीलमहानील मणिप्रवरवेदिकं मणिप्रवरवेदिकम् जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानील मणिप्रवरवेदिकम् विद्रुमेण विचित्रेण विद्रुमेण विचित्रेण मणिभिश्च महाधनैः मणिभिश्च महाधनैः विद्रुमेण विचित्रेण विद्रुमेण विचित्रेण मणिभिश्च महाधनैः मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिः निस्तुलाभिश्च मुक्ताभिः तलेनाभिविराजितम् तलेनाभिविराजितम् निस्तुलाभिश्च मुक्ताभिः निस्तुलाभिश्च मुक्ताभिः तलेनाभिविराजितम् तलेनाभिविराजितम् विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिः तलेनाभिविराजितम् चन्दनेन च रक्तेन चन्दनेन च रक्तेन तपनीयनिभेन च तपनीयनिभेन च चन्दनेन च रक्तेन चन्दनेन च रक्तेन तपनीयनिभेन च तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम् आदित्यतरुणोपमम् सुपुण्यगन्धिना युक्तम् सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम् आदित्यतरुणोपमम् चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम् विमानं पुष्पकं दिव्यम् विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः आरुरोह महाकपिः विमानं पुष्पकं दिव्यम् विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः आरुरोह महाकपिः तत्रस्थः स तदा गन्धम् तत्रस्थः स तदा गन्धम् पानभक्ष्यान्न सम्भवम् पानभक्ष्यान्न सम्भवम् तत्रस्थः स तदा गन्धम् तत्रस्थः स तदा गन्धम् पानभक्ष्यान्न सम्भवम् पानभक्ष्यान्न सम्भवम् विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः तत्रस्थः स तदा गन्धम् पानभक्ष्यान्न सम्भवम् दिव्यं सम्मूर्छितं जिघ्रद् दिव्यं सम्मूर्छितं जिघ्रद् रूपवन्तमिवानिलम् रूपवन्तमिवानिलम् दिव्यं सम्मूर्छितं जिघ्रद् दिव्यं सम्मूर्छितं जिघ्रद् रूपवन्तमिवानिलम् रूपवन्तमिवानिलम् सगन्धस्तं महासत्त्वं सगन्धस्तं महासत्त्वं बन्धुर्बन्धुविमोत्तमम् बन्धुर्बन्धुविमोत्तमम् सगन्धस्तं महासत्त्वं सगन्धस्तं महासत्त्वं बन्धुर्बन्धुविमोत्तमम् बन्धुर्बन्धुविमोत्तमम् दिव्यं सम्मूर्छितं जिघ्रद् रूपवन्तमिवानिलम् सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम्। इत एहीत्युवाचेव इत एहीत्युवाचेव तत्र यत्र स रावणः तत्र यत्र स रावणः इत एहीत्युवाचेव इत एहीत्युवाचेव तत्र यत्र स रावणः तत्र यत्र स रावणः ततस्तां प्रस्थितशालां ततस्तां प्रस्थितशालां। ददर्श महतीं शुभां। ददर्श महतीं शुभां। ततस्तां प्रस्थितशालां। ततस्तां प्रस्थितशालां। ददर्श महतीं शुभां। ददर्श महतीं शुभाम्। इत एहीत्युवाचेव तत्र यत्र स रावणः। ततस्तां प्रस्थितशालां ददर्श महतीं शुभाम्। रावणस्य मनःकान्तां। रावणस्य मनःकान्तां। शान्तामिव वरस्त्रियं। शान्तामिव वरस्त्रियं। रावणस्य मनःकान्तां। रावणस्य मनःकान्तां। शान्तामिव वरस्त्रियं। शान्तामिव वरस्त्रियं। मणिसोपानविकृतां। मणिसोपानविकृतां। हेमजालविराजितां। हेमजालविराजितां। मणिसोपानविकृतां। मणिसोपानविकृतां। हेमजालविराजितां। हेमजालविराजितां। रावणस्य मनःकान्तां शान्तामिव वरस्त्रियं मणिसोपानविकृतां हेमजालविराजितां। स्फाटिकैरावृततलां। स्फाटिकैरावृततलां। दन्तां तरितरूपिकां। दन्तां तरितरूपिकां। स्फाटिकैरावृततलां। स्फाटिकैरावृततलां। दन्तां तरितरूपिकां। दन्तां तरितरूपिकां। मुक्ताभिश्च प्रवालैश्च। मुक्ताभिश्च प्रवालैश्च। रूप्य चामीकरैरपि। रूप्य चामीकरैरपि। मुक्ताभिश्च प्रवालैश्च। मुक्ताभिश्च प्रवालैश्च। रूप्य चामीकरैरपि। रूप्य चामीकरैरपि। स्फाटिकैरावृततलां दन्तां तरितरूपिकां मुक्ताभिश्च प्रवालैश्च रूप्य चामीकरैरपि। विभूषितां मणिस्तम्भैः। विभूषितां मणिस्तम्भैः। सुबहुस्तम्भभूषितां। सुबहुस्तम्भभूषितां। विभूषितां मणिस्तम्भैः। विभूषितां मणिस्तम्भैः। सुबहुस्तम्भभूषितां। सुबहुस्तम्भभूषितां। समैरुजिभिरत्युच्चैः। समैरुजिभिरत्युच्चैः। समन्तात् सुविभूषितैः। समन्तात् सुविभूषितैः। समैरुजिभिरत्युच्चैः। समैरुजिभिरत्युच्चैः। समन्तात् सुविभूषितैः। समन्तात् सुविभूषितैः। विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषितां समैरुजुभिरत्युच्चैः समन्तात् सुविभूषितैः। स्तम्भैः पक्षैरिवात्युच्चैः। स्तम्भैः पक्षैरिवात्युच्चैः। दिवं सम्प्रस्थितामिव। दिवं सम्प्रस्थितामिव। स्तम्भैः पक्षैरिवात्युच्चैः। स्तम्भैः पक्षैरिवात्युच्चैः। दिवं सम्प्रस्थितामिव। दिवं सम्प्रस्थितामिव। महत्या कुथयास्तीर्णां। महत्या कुतयास्तीर्णां। पृथिवी लक्षणाङ्कया। पृथिवी लक्षणाङ्कया। महत्या कुथयास्तीर्णां। महत्या कुतयास्तीर्णां। पृथिवी लक्षणाङ्कया। पृथिवी लक्षणाङ्कया। स्तम्भैः पक्षैरिवात्युच्चैः दिवं सम्प्रस्थितामिव महत्या कुतयास्तीर्णां पृथिवी लक्षणाङ्कया। पृथिवीमिव विस्तीर्णां। पृथिवीमिव विस्तीर्णां। सराष्ट्रगृहमालिनीं। सराष्ट्रगृहमालिनीं। पृथिवीमिव विस्तीर्णां। पृथिवीमिव विस्तीर्णां। सराष्ट्रगृहमालिनीं। सराष्ट्रगृहमालिनीं। नादितां मत्तविहगैः। नादितां मत्तविहगैः। दिव्यगन्धादिवासितां। दिव्यगन्धादिवासितां। नादितां मत्तविहगैः। नादितां मत्तविहगैः। दिव्यगन्धाधिवासितां। दिव्यगन्धादिवासितां। पृथिवीमिव विस्तीर्णां सराष्ट्रगृहमालिनीं। नादिता मत्तविहगैः दिव्यगन्धादिवासिताम् पराध्यास्तरणोपेताम् पराध्यास्तरणोपेताम् रक्षोधिपनिषेविताम् रक्षोधिपनिषेविताम् पराध्यास्तरणोपेताम् पराध्यास्तरणोपेताम् रक्षोधिपनिषेविताम् रक्षोधिपनिषेविताम् धूम्राम् अगरुधूपेन धूम्राम् अगरुधूपेन विमलां हंसपाण्डराम् विमलां हंसपाण्डराम् धूम्राम् अगरुधूपेन धूम्राम् अगरुधूपेन विमलां हंसपाण्डराम् विमलां हंसपाण्डराम् पराध्यास्तरणोपेताम् रक्षोधिपनिषेविताम् धूम्राम् अगरुधूपेन विमलां हंसपाण्डराम् चित्रां पुष्पोपहारेण चित्रां पुष्पोपहारेण कल्माषेमिव सुप्रभाम् कल्माषीमिव सुप्रभाम् चित्रां पुष्पोपहारेण चित्रां पुष्पोपहारेण कल्माषेमिव सुप्रभाम् कल्माषीमिव सुप्रभाम् मनः संह्लादजननीम् मनः संह्लादजननीम् वर्णस्यापि प्रसादिनीम् वर्णस्यापि प्रसादिनीम् मनः संह्लादजननीम् मनः संह्लादजननीम् वर्णस्यापि प्रसादिनीम् वर्णस्यापि प्रसादिनीम् चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभाम् मनः संह्लादजननीम् वर्णस्यापि प्रसादिनीम् तां शोकनाशिनीं दिव्याम् तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव श्रियः सञ्जननीमिव तां शोकनाशिनीं दिव्याम् तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थेश्च इन्द्रियाणीन्द्रियार्थैश्च पञ्च पञ्चभिरुत्तमैः पञ्च पञ्चभिरुत्तमैः इन्द्रियाणीन्द्रियार्थैश्च इन्द्रियाणीन्द्रियार्थैश्च पञ्च पञ्चभिरुत्तमैः पञ्च पञ्चभिरुत्तमैः तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैश्च पञ्च पञ्चभिरुत्तमैः तर्पयामास मातेव तर्पयामास मातेव तदा रावणपालिता तदा रावणपालिता तर्पयामास मातेव तर्पयामास मातेव तदा रावणपालिता तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयं स्वर्गोऽयं देवलोकोऽयं इन्द्रस्येयं पुरी भवेत् इन्द्रस्येयं पुरी भवेत् स्वर्गोऽयं देवलोकोऽयं स्वर्गोऽयं देवलोकोऽयं इन्द्रस्येयं पुरी भवेत् इन्द्रस्येयं पुरी भवेत् तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयं इन्द्रस्येयं पुरी भवेत्।